नारायणीयं दशकम् एय्टि एय्ट् सन्दानगोपालचरित्रं सर्वत्र गोविन्दनामसङ्गीतनं गोविन्द गोविन्द प्राकेवाचार्यपुत्राकृदिनिशमनया स्वीय षट्सूनुवीक्षां काङ्क्षन्त्या माधुरुक्त्या सुतलभुवि पलिं प्राप्य तेनार्चितस्त्वं धातुशाभात् हिरण्यान्विदकशिभुभवान् शौरिजान् कंसभग्नान् आनीयैनान् प्रदर्श्य स्वपदमनयथा पूर्वपुत्रान् मरीचेः श्रुददेव यदि श्रुतं द्विजेन्द्रं बहुलाश्वं नृपतिं च भक्तिपूर्णं युगब कामो मिथिलां प्रापित समेतः गच्छन् द्विमूर्तिरुभयोः युगपन्निकेतं एकेन भूरिविभवैः विहितोपचारः अन्येन दत्तिनपृतैश्च फलौतनात्यैः तुल्यं प्रसेदित तदाथ च मुक्तिमाभ्याम् भूयो तद्वारवत्यां द्विजतनयमृतिं तत्प्रलापानबित्वं। को वा दैवं निरन्त्यादिति किल कथयन् विश्ववोढाप्यसोढाः जिष्णो गर्वं विनेतुं त्वयि मनुजधिया कुण्ठितां चास्य बुद्धिं तत्त्वारूढां विधातुम् परमदमपदप्रेक्षणे नेति मदुन्ये नष्टा अष्टास्य पुत्राः पुनरपि तव तूपेक्षया कष्टवादः स्पष्टो जातो जनानामतदवसरे द्वारकामारपार्थः मैत्र्या तत्रोषिदोऽसौ नवमसुदमृतौ विप्रवर्यप्ररोदं श्रुत्वा चक्रे अनुबहृदसुतः सन्निवेक्ष्ये कृशानु मानीसत्त्वामपृष्ट्वा द्विजनिलय गतो पाणजालैर्मखास्त्रैः रुन्धानः पुनरपिसगसा पुनरपि सगसा दृष्टनष्ठे कुमारे यां यामैत्रीं तथान्याः सुरवरनगरी वित्तया सात्य सत्यो मोघोत योगपतिष्यन हुदभुजि भवता सस्मितं वारितो भूत सार्थम तेन प्रदीची दिशमति जविना व्यन्दने नाभियातो लोकालोकं यतीतः तिमिरभरमथो चक्रधाम्ना निरुन्धन् चक्रां शुक्लिष्टदृष्टिं स्थितमथ विजयं पश्य पश्येति वारां पारे त्वं प्राददर्शः किमपि हि दूरदूरं पदं ते तत्रासीनं भुजङ्कादिपशयनतले दिव्यभूषायुधात्यैः आवीतं पीतचेलं प्रतिनवजलदश्यामलं श्रीमदङ्गं मूर्तीनामिशीतारं परमिकदिसृणा मेघमर्थं श्रुतिना त्वामेव त्वं परात्मन् प्रियसखसहितो नेमिथक्षे

युवा मामेव त्वा वधिगविवृतान्दर्हितया विभिन्नौ सन्त्रष्टुं स्वयमहमहार्षं द्विजसुतान् न एतं त्राकेनान् इति खलु वितीर्णान् पुनरमून् द्विजायादाया दाः पाण्डुजनुषा um uh. एवं नानाविहारैः जगदपि रमयन् वृक्षिवंशं प्रपुष्णन् नीजानो यज्ञभेदैः अतुलविकृतिभिः प्रीणयन्नेन नेत्राः भूभारक्षेपदाम्भात् पदकमलजुषां मोक्षणायावतीर्नग पूर्णं ब्रह् मैव साक्षात् यदुषु मनुजता रूक्षितस्त्वं व्यलासीः प्रायेण द्वारवध्या अवृततयि नारदस्त्वत्र सार्त्त्रः तस्मालेभे खलु सुकृदनिधिः त्वत्पिदा तत्वबोधं। भक्तानामक्रयायि स च खलु मदिमान् उत्तवस्त्वत्त एव प्राप्तो विज्ञानसारं सखिलजनहितायाधुनास्ते पदर्यां। सोऽयं कृष्णावदारो जयति तव विभो यत्र सौहार्तपीतिः स्नेहद्वेषानुराग प्रभृतिभिरतुलैः अश्रमैर्योगभेदैः आर्तिं तीर्त्वा समस्ताम् अमृतपदमगुः सर्वदः सर्वलोकाः विश्वार्तिशान्त्यै भवनपुरपते भक्तिपूर्त्यै च भूयाः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द